सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य सप्तमः श्लोकः। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना। पदच्छेदः। कालाख्यशक्तिं प्रलयावसाने प्रबोधय इति आदिशता किल आदौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्र अखिलजीवधाम्ना। अन्वयः। तत्र आदौ परिसुप्तशक्तिव्रजेन अखिलजीवधाम्ना त्वया प्रलयावसाने मां प्रबोधय इति कालाख्यशक्तिम् आदिशता प्रसुप्तं किल। त्वया प्रसुप्तं प्रलयारम्भे भगवता प्रसुप्तं। कीदृशेन त्वया प्रसुप्तं पश्यामः। तत्र आदौ तत्र तदा तत्र आदौ प्रलयारम्भे नैमित्तिक प्रलयारम्भे परिसुप्तशक्तिव्रजेन परिसुप्तानां शक्तीनां व्रजः यस्मिन् तेन तथा भूतेन परिसुप्तः निलीनः सुप्तः व्रजः समूहः। शक्तयः काः सन्ति। मूलप्रकृति महदहङ्कारादयः शक्तयः सत्त्वरजस्तमो गुणाः कालः स्वभावः इत्यादयः। भगवति ताः शक्तयः प्रलयकाले परिसुप्ताः आसन्, अर्थात् भगवति लीनाः आसन्। लीनानां मूलप्रकृति महदहङ्कारादि शक्तिसमूहेन परिसुप्त शक्तिव्रजेन अखिलजीवधाम्ना त्वया अखिलानां जीवानां धाम्ना धामन् गृहम् अतिचिरकालं विश्रमस्थानभूतेन आश्रयत्वेन संसारदुःखखिन्नानां सर्वेषां जीवानाम् अतिचिरं विश्रमस्थानभूतेन अखिल जीवधाम्ना त्वया भगवता विष्णुना प्रलयावसाने प्रलयस्य अवसाने अन्ते चतुर्युगसहस्रलक्षणायाः रात्रेः अवसाने सति मां प्रबोधय मां प्रतिबोधय उत्थापय। प्रपूर्वकात् बुध धातोः नियन्तात् लोट्लकारे परस्मैपदे मध्यमपुरुषे एकवचनं मां प्रबोधय इति एवं प्रकारेण कालाख्यशक्तिम् आदिशता त्वया कालाख्यशक्तिम् आज्ञां कुर्वता आदिशता शत्रन्तं तृतीया पुल्लिङ्गे एकवचने रूपम् आज्ञापयता कालाख्या शक्तिः कालः इति आख्या नाम यस्याः सा कालाख्या सा शक्तिश्च तां कालाख्यशक्तिम् आदिशता त्वया भगवता विष्णुना प्रसुप्तं किल। पुराण इतिहासप्रसिद्धिं सूचयति किल इत्यनेन। त्वया प्रसुप्तं किल निद्रायाः पूर्वं भगवान् प्रलयावसाने अर्थात् दिनारम्भे त्वं मां प्रबोधय इति कालाख्यशक्तिं सूचितवान्। अनन्तरं कालाख्यशक्त्या सह स्वापं निद्रां कर्तुम् आरब्धवान् इति यावत् कालाख्यशक्त्या अभेदम् अवलम्ब्य स्थितम्।
शक्तिमतोः अभेदम् अवलम्ब्य स्थितं प्रसुप्तं त्वया प्रसुप्तम्। प्रलयारम्भे लीनानां मूलप्रकृतिमहदहङ्कारादिशक्तिसमूहेन सह सर्वेषां जीवात्मनाम् आधारभूतेन भगवता विष्णुना प्रलयावसाने मां प्रबोधय इत्येवं कालाख्यशक्तेः आज्ञां कुर्वता पुनः तया सह अभेदम् अवलम्ब्य निद्रा समारब्धा इति सारः। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।